भक्तामरप्रणतमौलिमणिप्रभाणां मुद्योतकं वितानं, सम्यक् प्रणम्यजिनपादयुगं युगादा वालम्बनं भवजलैपततां जनानां यः संस्तुतः सकलवाङ्मयतात्वबोधा दुदूतबुद्धिपटुभूरलोकनाथ स्त्रोत्र जगत्र चित्तरुदारे स्तोषे कि तम प्रथम जिनेद्रम बुद्ध विनाबुर्जित पादीठ स्तोतुं समुद्यतमतिर्विगतृपोऽहं बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्या कैच्छति जनः सहसा गृहीतुं वक्तुं गुणान् गुणसमुदृशशाङ्ककान्त कस्ते क्षमः सुरगुरु प्रतिमो भी बुद्ध्या कल्पांत काल पवनोद्यतनाक्र चक्रम को वातरी तुमलमंबुनि सोहम तथा पितव भक्ति वशान मुनीशा कर्तुम स्तवं विगत शाक्तिरपी प्रवत्त प्रीत्यात्मवीर्यमविचारिमृगोमृगेन्द्रं नाभ्येति किं निजशिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतं परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान् मां यत्कोकिलः किल मधुरं विरौति तच्चारुचाम्रकलिकानि करैकहेतु त्वत्संस्तवे न भव सन्ततिसन्निबद्धं पापं क्षणात् क्षयमुपेति शरीरभाजाम् आक्रन्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्दकारम् मत्वेति नाथ तव संस्तवनं तामारभ्यते तनुदियापि तव प्रभावात् चेतो हरिष्यति शतं नलिनीदलेषु मुक्ता फलद्युतिमुपैतिनूदबिन्दु आस्तां तवस्तव स्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणं कुरुते प्रभेव पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवनभूषणभूतनाथ भूतेर्गुणैर्भुवि भवन्तमभीष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किम्वा भूत्याश्रितं यैहनात्मसमं करोति दृष्ट्वा भवन्त मणिमेष विलोकनीयं नान्यत्र तोषं उपयाति जनास्य च पीत्वा पयः शशिखरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधे रसितुं कैच्छेत् येषान्तरागरुचिभिः परमाणुभिस्वं निर्मापितस्त्रिभुवनैः कललामभूत् तावंत एव खलु ते प्यणव यते समानम परम नहि रूपमस्ति वक्त्रं क्वते सुर नरो रघनेत्रहारी निशेष निर्जित जगत्रितयोपमानं कलङ्कमलिनं कलिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्कलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति येष श्रिता नाथमेकम् कस्तान्निवारयति सञ्चरतो यथेष्टं चित्रं किमात्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो नविकारमार्गं कल्पान्तकालमरुता चलिता चलेन किं चलितं कदाचित् निर्धूमवतिरपवर्जिततैलपुर कृष्णं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतं चलिता चलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाश नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोसि निरुद्ध महाप्रभाव सूर्यातिशायि महिमासि मुनिन्द्रलोके नित्योदयं दलितमोहमहान्धकारम् गम्यं नराहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बं किं शर्वरीषु शशिनान्निविव स्वता वा युष्मन्मुखेन्दुदलिते सुतमासुनाथ निष्पन्न शाली वन शालिनी जीवलोके कार्यम किया जल दरे जल भार नम्रे ज्ञानम यथा नेवम तथा हरिहरादिषु नायकेषु तेजस्फुरन्मणिषु याति यथा महत्वम नेवं तु काचशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा द्रष्टे सुयेशु हृदयं त्वयितोषमेति किं वीक्षितेन भवता भुवि येन नान्य कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतसो जनयन्ति पुत्रान् नान्यासु तदुपमं जननी प्रसूता सर्वादिशो भानि भानि सहस्ररश्मिं प्राच्यवदीर्जनयति स्फुरदंशुजालम् मामनन्ति मुनयः परमं पुमंस मादित्यवर्णममलं तमसः परस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युम् नान्यशिव शिवपदस्य मुनिन्द्रपन्थामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त बुद्धस्त्वमेव विबुधार्जितबुद्धिबोधात् तं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमः स्त्रिभुवनातिहरायनाथ तुभ्यं नमः चितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवो दधिशोषणाय को विस्मयोऽत्र यदीनां गुणैरशेषै त्वं संश्रितो निरवकाशतया मुनीश दोषेरुपात्तविधाश्रयजातगर्वै स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चेरशोकतरुसंश्रितमुन्मयूख मा भातिरूपममलं भवतो स्पष्टोल्लसत्किरणमास्ततमो बिम्बं रवेरिव सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपु कनकावदातं बिम्बं वियाद्विलसदंशुलता वितानं तुङ्गोदयादृशिरसिवसहस्ररस्मे कुन्दावदात् चलचामरचारुशोभं विभ्राजते तव वपुः कलद्योतकान्तम् उद्यच्छशाङ्कशुचिनिर्जरवारिधार मूर्चैस्तटं सुरगिरेरिवशातकुम्भं छत्रत्रयं तव विभाति शशाङ्ककान्त मूर्च स्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वर त्वहे मनवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामो पादोपदानि तवय पद्मानि तत्र विबुधा परिकल्पयन्ति इत्थं यथा तव विभूतिरभुज्जिनेन्द्र धर्मोपदेशनविधो न तथा परस्य यादृक्प्रभादिनकृतः बृहतान्धकार तादृक्कुतो ग्रहगणस्य विकाशिनोऽपि च्योतन्मदा विलविलोलकपोलमूल मात भ्रमाद्भ्रमरनादविवृद्धकोपम् एरावताभमिभमोद्यतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रिताना ने भगुम्बगदुज्ज्वलशोणितात् ताफलप्रकरभूषितभूमिभाग बद्धक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामतिक्रमयुगाचलशंश्रितं ना ते कल्पान्तकालपवनोद्यतवन्निकल्पम् दावानलं ज्वलितमो स्वलिंगं। विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्य रक्तेषणं समदकोकिलकण्ठनीलं क्रोधोदतं फणिनमुत्फणमापतन्तम् आक्रामतिक्रमयुगेन निरस्तशङ्कस् त्वन्नामनागदमनि हृदि यस्य पुंसा

कुन्ताग्रभिन्नगज शोणितवारिवाह वेगावतारतरणातुरयोध भीमे यूते जयं विजित दुर्जय लभन्ते चक्र। पीठ भय दोलवण नक्रचक्र वांगनो पीठभयदोलवण बाढ़तरंगशिखर रंग स्थितयान पात्र विहाय भवत स्मृणा उद्भूतभीषणजलोदरभारभुग्ना शोच्यां दशामुपगताश्च्युतजीविताशा त्वत्पादपङ्कजरजमृतदीर्घदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा आपा कण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं रहन्निगडकोटिनिग्रष्टजङ्गा गडकोटिनिघ्रष्टजङ्गा त्वन्नाममन्त्रमनिशं मनुजा स्मरन्त सद्य स्वयं विगतबन्धभया भवन्ती माता द्विपेन्द्रमृगिराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशु नाशमुपयाति भयं भि यस्तावकं स्तवमिमं मतिमानधीते स्त्रोस्रज तव गुणे निबद्धा भक्तिया मै रुचिवर्ण विचिपुष्पा धत्ते जनो यई कंठगतामजस््रम तं मन तोमश लक्ष्मी तं मन समुपेति लक्ष्मी